Spine straight, close your eyes, take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in, hold it there. Oh, oh, oh. Om Shri Ganeshaaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahma Vidvaram Sadgurum Brahma Vidvaram Yo Antah Pravishya Mama Vacham Imam Prasuptam सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांशहस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Valmiki Ramayana session. We are in the first Kanda, Balakanda only. We have finished first 37 sargas. Okay. So hopefully today also we will finish couple of them by His grace. First one would finish very easily. Second one also should finish. Let's probably the third one. Yes, all of you can raise hands, those who want to volunteer, and we'll quickly get into it. And I sips of water. Okay. So, Ashtatrimsha Sarga, we are starting 38, the narrative of King Sagara, a former king of Ayodhya and forefather of Sri Ram. So that's the story we are going to see today. Let's start. Tang kathang kaushiko rame साङ्कथां कौशिको रामे निवेद्य मधुराक्षरम् निवेद्य मधुराक्षराम् निवेद्य मधुराक्षराम् निवेद्य मधुराक्षराम् पुनरेवापरं वाक्यम् पुनरेवापरं वाक्यम् काकुत्स्थमिदमब्रवीत् काकुत्स्थमिदम् अब्रवीत् अयोध्याधिपतिर्वीरः अयोध्याधिपतिर्वीरः सिन्नराधिपः पूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा सगरो नाम धर्मात्मा प्रजाकामः स चाप्रजः प्रजाकामस्य चाप्रजः वैदर्भदुहिता राम वैदर्भदुहिता राम केशिनी नाम नामतः केशिनी नाम नामतः
ज्येष्ठा सगरपत्नी सा ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी धर्मिष्ठा सत्यवादिनी अरिष्टनेमिर्दुहिता अरिष्टनेमिर्दुहिता पर्णभगिनी तु सा सुपर्णभगिनी तु सा प्रिया सगरस्यासीत् द्वितीया सगरस्यासीत् पत्नी सुमतिसंज्ञिता पत्नी सुमतिसंज्ञिता ताभ्यां सह महाराजः ताभ्यां सह महाराजः पत्नीभ्यां तप्तवांस्तवः पत्नीभ्यां तप्तवांस्तपः निभ्यां तप्त पत्नीभ्यां तप्तवांस्तपः हिमवन्तं समासाद्य हिमवन्तं समासाद्य भृगुप्रस्रवणो गिरौ भृगुप्रस्रवणे गिरौ अथ वर्षशते पूर्णे अथ वर्षशते पूर्णे तपसाराधितो मुनिः तपसाराधितो मुनिः सगराय वरं प्रादात् सगराय वरं प्रादात् भृगुः सत्यवतां वरः भृगुः सत्यवतां वरः Do over here. There are 4 hands up and there are 24 verses. So each one will get 6 verses for this chapter. अथ अष्टात्रिंशः सर्गः तां कथां कौशिको रामे निवेद्य मधुराक्षरान् पुनरेवापरं वाक्यं काकुत्स्थमिदमब्रवीत् अयोध्याधिपतिर्वीरः पूर्वमासीनराधिपः सगरो नाम धर्मात्मा प्रजाकामस्य च प्रजः वैदर्भदुहिता राम केशिनी नाम नामतः ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी अरिष्टनेमिर्दुहिता सुपर्ण भगिनी तु सा द्वितीया सगरस्यासीत् पत्नी सुमतिसंज्ञिता ताभ्यां सह महाराजः पत्नीभ्यां ताभ्यां सह महाराजः पत्नीभ्यां तप्तवांस्तपः हिमवन्तं समासाद्य भृगुप्रेस्रवणे गिरौ Pra. हिमवन्तं समासाद्य भृगुप्रस्रवणे गिरौ भृगुप्रस्रवणे गिरौ अथ वर्षशते पूर्णे तपसाराधितो मुनिः सगराय वरं प्रादात् भृगः सत्यवतां वरः. Thank you, Lavitama. For the next chapter, we need the hand, so don't lower your hand. So the first one was that Athashtatrimsha you should say. You cannot say Ashtatrimsha. You should then do Athashta. If you are going to say that, and then you have to do Athashtatrim. I forgot to tell you that the method. I'll tell you later, but it is like Athashtatrimsha Sarga by reading. Okay. Having narrated to Sri Rama in sweet accents the aforesaid story, Vishwamitra's Aeon of Kusha further related the following other narrative to the Aeon of Kakutstha. In the days of old, O heroic Ram, there was a king Sagara by name who ruled over Ayodhya and whose mind was given to piety, and being issueless, he longed for progeny. A daughter of king of Vidarbha, known by the name of Keshini, O Rama, was the eldest wife of Sagara.
She was extremely pious and truthful. The second wife of Sagara was named as Sumati. She was really speaking a daughter of sage Arishtanemi, nicknamed as Kashyapa, and a sister of Suparna, another name of Garuda, the king of birds and the carrier of Lord Vishnu. Having reached the Himalaya mountain, the great king practiced asceticism on an offshoot of the Himalayas. Bhrigu Prashravana by name, along with his aforesaid two wives, propitiated by his ascesis, the sage Bhrigu, a mind-born son of Brahma, the foremost of the votaries of truth, conferred a boon on Sagara when 100 years had been completed. तां कथां कौशिको रामे निवेद्य मधुराक्षरान् पुनरेवापरं वाक्यं काकुत्स्थमिदमब्रवीत् अयोध्याधिपतिर्वीर पूर्वमासीन्नरा अयोध्याधिपतिर्वीरः पूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा प्रजाकामः स चाप्रजः वैदर्भदुहिता राम केशिनी नाम नामतः ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी अरिष्टनेमेर्दुहिता सुपर्ण भगिनी तु सा द्वितीया सगरस्यासीत् पत्नी सुमति संज्ञिता ताभ्यां सह महाराजः पत्नीभ्यां तप्तवंस्तपः हिमवन्तं समासाद्य भृगुप्रस्रवणे गिरौ अथ वर्षशते पूर्णे तपसाराधितो मुनिः सगराय वरं प्रादात् भृगुः सत्यवतां वरः. Next 6 verses. अपत्यलाभः सुमहान् अपत्यलाभः सुमहान् भविष्यति तवानघ भविष्यति तवानघ कीर्तिं चाप्रतिमान् लोके कीर्तिं च प्रतिमान् लोके प्राप्स्यसे पुरुषर्षभ प्राप्स्यसे पुरुषर्षभ एका जनयिता तात एका जनयिता तात पुत्रं वंशकरं तव पुत्रो वंशकरं तव षष्टिं पुत्रसहस्राणि षष्टिं पुत्रसहस्राणि अपराजनयिष्यति अपराजनयिष्यति भाषमाणं महात्मानं भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम् राजपुत्र्यौ प्रसाद्यतम् ऊचतुः परमप्रीते ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा कृताञ्जलिपुटे तदा एकः कस्यासुतो ब्रह्मन् एकः कस्यासुतो ब्रह्मन् का बहून् जनयिष्यति का बहून् जनयिष्यति श्रोतुमिच्छावहे ब्रह्मन् श्रोतुमिच्छावहे ब्रह्मन् सत्यमस्तु वचस्तवः सत्यमस्तु वचस्तवः तस्योस्तद्वचनं श्रुत्वा तस्योस्तद्वचनं श्रुत्वा भृगुः परमधार्मिकः भृगुः परमधार्मिकः उवाच परमां वाणीम् उवाच परमां वाणीम् स्वच्छन्दोऽत्र विधीयता स्वच्छन्दोऽत्र विधीयताम् स्वच्छन्दोऽत्र विधीयताम् एको वंशकरो वास्तु एको वंशकरो वास्तु बहवो वा महाबलाः बहवो वा महाबलाः कीर्तिमन्तो महोत्साहाः कीर्तिमन्तो महोत्साहाः
का वा कौवरमिच्छति का वा कौवरमिच्छति अपत्यलाभः सुमहान् भविष्यति तवानघ कीर्तिं च प्रतिमान् लोके प्राप्स्यसे पुरुषर्षभ एका जनयिता तात पुत्रो वंशकरं तव षष्टिं पुत्रसहस्राणि अपाराजनयिष्यति भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम् ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा एकः कस्यासुतो ब्रह्मन् का बाहून् जनयिष्यति not ba bahun बहून् का बहून् जनयिष्यति श्रोतुमिच्छावहे ब्रह्मन् सत्यमस्तु वचस्तवः श्रोतुमिच्छावहे ब्रह्मन् सत्यमस्तु वचस्तवः तयोस्तद्वचनं श्रुत्वा तयोस्तद्वचनं श्रुत्वा भृगुः परमधार्मिकः उवाच परमौ वाणीं स्वच्छन्दोऽत्र विधीयताम् एको वंशकरो वास्तु बहवो वा महाबलाः कीर्तिमन्तो महोत्साहाः का वा कौवरमिच्छति. Thank you, Nikhila. Okay, he said, good, many sons will be born to you, O sinless one, and you will attain unequaled fame in the world, O jewel among men. One wife of yours will bear you a son that will perpetuate your race, O dear one, while the other will give birth to 60,000 sons. Propitiating that exalted soul, the sage Bhrigu, while he was speaking as aforesaid, the two princesses, the daughters of King of Vidarbha and sage Kashyapa, the king of sages, respectively, who were supremely delighted to hear of the boon granted by him, submitted on that occasion with folded hands as follows. We wish to hear by which of us will be born a single son, and which, O Holy One, will give birth to many. Let your prediction be true, O sage. Hearing that question of theirs, the supremely pious Bhrigu gave the following excellent reply. Let your own will be enforced in this matter. In one case, there will be a single son that will perpetuate the race, and in the other, many mighty and renowned sons full of great daring. Which of you would have which boon? Apatyalabha sumahan bhavishyati tavanagh कीर्तिं च प्रतिमान् लोके प्राप्स्यसे पुरुषर्षभ एका जनयिता तात पुत्रं वंशकरं तव षष्टिं पुत्रसहस्राणि अपराजनयिष्यति भाषमाणं महात्मानं राजपुत्र्यौ प्रसाद्यतम् ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा एकः कस्यासुतो ब्रह्मन् का बहून् जनयिष्यति श्रोतुमिच्छावहे ब्रह्मन् सत्यमस्तु वचस्तव तयोस्तद्वचनं श्रुत्वा भृगुः परमधार्मिकः उवाच परमां वाणीं स्वच्छन्दोऽत्र विधीयताम् एको वंशकरो वास्तु बहवो वा महाबलाः कीर्तिमन्तो महोत्साहाः का वा कौवरमिच्छति. Radhakrishnan ji, for next 6 verses. मुनेस्तु वचनं श्रुत्वा केशिनी रघुनन्दन पुत्रं वंशकरं राम जग्राह नृपसन्निधौ षष्टिं पुत्रसहस्राणि
सुपर्णभगिनी तदा सुपर्णभगिनी तदा महोत्साहान् कीर्तिमतः महोत्साहान् कीर्तिमतः जग्राह सुमतिः सुतान् जग्राह सुमतिः सुतान् प्रदक्षिणमृषिं कृत्वा प्रदक्षिणमृषिं कृत्वा शिरसाभिप्रणम्यतम् शिरसाभिप्रणम्यतम् जगामस्वपुरं राजा जगाम स्वपुरं राजा सभार्यो रघुनन्दन सभार्यो रघुनन्दन अथ काले गते तस्य अथ काले गते तस्य ज्येष्ठा पुत्रं व्यजायत ज्येष्ठा पुत्रं व्यजायत असमञ्ज इति ख्यातम् असमञ्ज इति ख्यातम् केशिनी सगरात्मजम् केशिनी सगरात्मजम् सुमतिस्तु नरव्याघ्र सुमतिस्तु नरव्याघ्र गर्भतुम्बं व्यजायत गर्भतुम्बं व्यजायत षष्ठिः पुत्रसहस्राणि षष्टिः पुत्रसहस्राणि तुम्बभेदाद्विनिःसृताः तुम्बभेदाद्विनिःसृताः कृतपूर्णेषु कुम्भेषु कृत कृत कृतपूर्णेषु कुम्भेषु धात्र्यस्तान् समवर्धयन् दात्र्यस्तान् समवर्धयन् कालेन महता सर्वे कालेन महता सर्वे यौवनं प्रतिपेदिरे यौवनं प्रतिपेदिरे मुनेस्तु भजनं श्रुत्वा केशिनी मधुनन्दन पुत्रं वंशकरं राम जग्राह नृपसन्निधौ षष्टिं पुत्रसहस्राणि सुवर्णभगिनी तदा महोत्साहान् कीर्तिमतः जग्राह सुमतिः सुतान् प्रदक्षिणमृषिं कृत्वा शिरसाभिप्रणम्यतम् जगाम स्वपुरं राजा सभार्यो रघुनन्दन अथ काले गते तस्य ज्येष्ठा पुत्रं व्यजायत असमञ्च इति ख्यातं केशिनी सगरात्मजं सुमतिस्तु नरव्याघ्र गर्भतुब्धं व्यजायत षष्टिः पुत्रसहस्राणि तुम्बभेदाद्विनिःसृताः कृतपूर्णेषु कुम्भेषु दात्र्यस्तान् समवर्धयन् कालेन महदा सर्वे यौवनं प्रतिपेदिरे. Hearing the sage's reply, Keshini, the senior queen, for her part, O scion of Raghu, preferred in the presence of the king a son that would perpetuate the line, O Rama. Thereupon Sumati, Garuda's sister, sought 60,000 renowned sons full of great daring. Going round the sage clockwise and saluting him with his head bent low, the king returned to his capital with his wives, O Rama. Now, when the time was right, the senior queen Keshini bore Sagara a son known by the name of Asamanja, sprung from his loins. Sumati, on the other hand, O tiger among the men, brought forth a fetus shaped like a bitter gourd. On the gourd, being split up, 60,000 male issues emerged from it. The nurses nurtured them, placing them in jars full of ghee. After a considerable period of time, all attained maturity. Munestu vachanam shrutva keshini raghunandana
पुत्रं वंशकरं राम जग्राह नृपसन्निधौ षष्टिं पुत्रसहस्राणि सुपर्णभगिनी तदा महोत्साहान् कीर्तिमतः जग्राह सुमतिः सुतान् प्रदक्षिणमृषिं कृत्वा शिरसाभिप्रणम्यतं जगाम स्वपुरं राजा सभार्यो रघुनन्दन अथ काले गते तस्य ज्येष्ठा पुत्रं व्यजायत असमञ्ज इति ख्यातं केशिनी सगरात्मजं सुमतिस्तु नरव्याघ्र गर्भतुम्बं व्यजायत षष्टिः पुत्रसहस्राणि तुम्बभेदाद्विनिसृताः घृतपूर्णेषु कुम्भेषु धात्र्यस्तान् समवर्धयन् कालेन महता सर्वे यौवनं प्रतिपेदिरे. Lataji, the last 6 to complete the chapter. अथ दीर्घेण कालेन अथ दीर्घेण कालेन रूपयौवनशालिनः रूपयौवनशालिनः षष्टिः पुत्रसहस्राणि षष्टिः पुत्रसहस्राणि सगरस्याभवंस्तदा सगरस्याभवंस्तदा स च ज्येष्ठो नरश्रेष्ठः स च ज्येष्ठ will be a द्वित्वः स च ज्येष्ठो नरश्रेष्ठः स च ज्येष्ठो नरश्रेष्ठः It is a sambodhan. Narashrestha only will keep. No visarga. Sorry. Sacha jyeshtho narashrestha. स च ज्येष्ठो नरश्रेष्ठः सगरस्यात्मसम्भवः सगरस्यात्मसम्भवः बालान् गृहीत्वा तु जले बालान् गृहीत्वा तु जले सरैवा रघुनन्दन सरैवा रघुनन्दन प्रक्षिप्य प्राह सन्नित्यम् प्रक्षिप्य प्राह सन्नित्यम् मज्जतस्तान् निरीक्ष्य वै मज्जतस्तान् निरीक्ष्य वै एवं पापसमाचारः एवं पापसमाचारः सज्जनप्रतिपादकः सज्जनप्रतिबाधकः पौराणामहिते युक्तः पौराणामहिते युक्तः पित्रा निर्वासितः पुरा पित्रा निर्वासितः पुरात् तस्य पुत्रंशुमान् नाम तस्य पुत्रोंशुमान् नाम असमञ्जस्य वीर्यवान् असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सम्मतः सर्वलोकस्य सर्वस्यापि प्रियं वदः सर्वस्यापि प्रियं वदः ततः कालेन महता ततः कालेन महता मतिः समभिजायत मतिः समभिजायत सगरस्य नरश्रेष्ठ सगरस्य नरश्रेष्ठ यजेयमिति निश्चितः सगरस्य नरश्रेष्ठ थर्ड लाइन इट इज सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता यजेयमिति निश्चिता कृत्वा निश्चयं राजा सकृत्वा निश्चयं राजा सोपाध्याय गणस्तदा सोपाध्याय गणस्तदा यज्ञकर्मणि वेदज्ञः यज्ञकर्मणि वेदज्ञः यष्टुं समुपचक्रमे
यष्टुं समुपचक्रमे। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डेष्टात्रिंशः सर्गः बालकाण्डेष्टात्रिंशः सर्गः। अथ दीर्घेण कालेन रूपयौवनशालिनः षष्टिः पुत्रसहस्राणि सगरस्याभवंस्तदा स च ज्येष्ठो नरश्रेष्ठ सगरस्यात्मसम्भवः बालान् गृहीत्वा तु जले सरैवा रघुनन्दन प्रक्षिप्य प्राह सन्नित्यं मज्जतस्तान् निरीक्ष्य वै एवं पापसमाचारः सज्जन प्रतिबाधकः पौराणामहिते युक्तः पित्रा निर्वासितः पुरात् तस्य पुत्रंशुमान् नाम असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सर्वस्यापि प्रियं वदः ततः कालेन महता मतिः समभिजायत सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता सकृत्वा निश्चयं राजा सोपाध्याय गणस्तदा यज्ञकर्मणि वेदज्ञः यष्टुं समुपचक्रमे। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डेष्टात्रिंशः सर्गः। After a long time, 60,000 sons endowed with comeliness and youthful vigor now stood by the side of King Sagara. The aforesaid eldest son of Sagara, however, O jewel among men, actually caught hold of infants, O scion of Raghu, every day, and throwing them into waters of the Sarayu, openly and heartily laughed to see them drowning. Thus given to sinful conduct and tormenting pious men and intent on doing harm to the citizens, the youth was exiled by his father from the capital. The valiant son of aforesaid Asamanja, Anshuman by name, on the other hand, was beloved of all people and spoke kindly to all. Then, after a considerable period of time, a firm resolve was made by Sagara that he should perform a sacrifice, O jewel among men. Having resolved upon sacrificial performance, the aforesaid king, who was well versed in the Vedas, made ready that very moment to undertake a sacrifice along with the help of his family priests. Thus ends the canto 38 in the Balakanda of glorious Ramayana of Valmiki, the work of Rishi and the oldest epic. अथ दीर्घेण कालेन रूपयौवनशालिनः षष्टिः पुत्रसहस्राणि सगरस्याभवंस्तदा स च ज्येष्ठो नरश्रेष्ठ सगरस्यात्मसम्भवः बालान् गृहीत्वा तु जले सरैवा रघुनन्दन प्रक्षिप्य प्राह सन्नित्यं मज्जतस्ता निरीक्ष्य वै एवं पापसमाचारः सज्जन प्रतिबाधकः पौराणामहिते युक्तः पित्रा निर्वासितः पुरात् तस्य पुत्रंशुमान् नाम असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सर्वस्यापि प्रियं वदः ततः कालेन महता मतिः समभिजायत सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता सकृत्वा निश्चयं राजा सोपाध्याय गणस्तदा यज्ञकर्मणि वेदज्ञः यष्टुं समुपचक्रमे
Om Tat Sat Ityarthe Srimad Ramayane Valmiki Adi Kavye Balakande Ashtadrimsha Sargaha Hari Om Tat Sat Shri Sita Ramachandra Arpanamastu. With His grace, we are sailing easily through one more sarga. We will go to the next. Athaikona Chatvarimsha Sargaha. In this, what we are going to see? Indra steals away the horse released by Sagara as a prelude to his horse sacrifice, Ashwamedha Yajna. His 60,000 sons proceed to excavate the earth in the quest of the horse, and the gods, in terror, apprise Brahma of this daring of theirs. So, first two will do 7 verses, the next two will do 6 verses, because this has 26 verses, 2 verses are extra. Vishwamitra Shrutva विश्वामित्रवच श्रुत्वा Thante Raghunandanaha तथान्ते रघुनन्दनः Vacha Paramapritaha उवाच परमप्रीतः Munindiptamivaanalam मुनिम् दीप्तमिवानलम् Shrotumichhami Bhadrante श्रोतुमिच्छामि भद्रन्ते विस्तरेण कथामिमाम् विस्तरेण कथामिमाम् पूर्वजो मे कथं ब्रह्मन् पूर्वजो मे कथं ब्रह्मन् यज्ञं वै समुपाहरत् यज्ञौ वै समुपाहरत् अस्य तद्वचनं श्रुत्वा तस्य तद्वचनौ श्रुत्वा कौतूहलसमन्वितः कौतूहलसमन्वितः विश्वामित्रस्तु काकुत्स्थम् विश्वामित्रस्तु काकुत्स्थम् काकुत्स्थम् विश्वामित्रस्तु काकुत्स्थम् उवाच प्रहसन्निव उवाच प्रहसन्निव श्रूयतां विस्तरो राम श्रूयतां विस्तरो राम नगरस्य महात्मनः सगरस्य महात्मनः शङ्करश्वशुरो नाम्ना शङ्करश्वशुरो नाम्ना हिमवानिति विश्रुतः हिमवानिति विश्रुतः स्वामित्वाच परमप्रीतः मुनीन् भद्रन्ते विस्तरेण कथामिमाम्. No, we have to do till 7. Can we wait? यतां विस्तरो राम सगरस्य महात्मनः शङ्करश्वशुरो नाम्ना हिमवानिति विश्रुतः. I'm sorry, my connection was down. No, we have to do 7, Lalita ji. Okay, now we have done 4. We have to do 3 more and then before you stop. Now, next you do only the 5, 6 and 7. Vindhya Parvatamasadya विन्ध्यपर्वतमासाद्य Nirikshete Parasparam निरीक्षेते परस्परम् Tayormadhye Samabhavat तयोर्मध्ये समभवत् Yajnasya Purushottama यज्ञस्य पुरुषोत्तम Sahidesho Naravyaghra सहि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि प्रशस्तो यज्ञकर्मणि
तस्याश्वचर्या काकुत्स्थ तस्याश्वतर्यं काकुत्स्थ दृढधन्वा महारथः दृढधन्वा महारथः अंशुमानकरोत्तात अंशुमानकरोत्तात सगरस्य मते स्थितः सगरस्य मते स्थितः तस्य पर्वणि तञ्यज्ञम् तस्य पर्वणि संयज्ञम् यजमानस्य वासवः यजमानस्य वासवः वेन्द्रपर्वतमासाद्य निरीक्षेते परस्परम् तयोर्मध्ये समभवत् यज्ञः स पुरुषोत्तम स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि तस्याश्वचर्यां काकुत्स्थ दृढधन्वा महारथः अंशुमानकरोत्तात सगरस्य मते स्थितः तस्य पर्वणि संयज्ञम् यजमानस्य वासवः. Thank you, Lalita ji. We'll read the meaning together. Nikhila ji, you come for next 7 and then all together we'll read the meaning. 8 to 14. Rakshasim tanumasthaya राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत् यज्ञियाश्वमपाहरत् ह्रियमाणे तु काकुत्स्थ प्रियमाणे तु काकुत्स्थ काकुत् ह्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः तस्मिन्नश्वे महात्मनः उपाध्याय गणाः सर्वे उपाध्यायगणाः सर्वे यजमानमथा ब्रुवन् यजमानमथा ब्रुवन् अयं पर्वणि वेगेन अयं पर्वणि वेगेन यज्ञियाश्वोपनीयते यज्ञियाश्वोपनीयते हर्तारञ्जहि काकुत्स्थ हर्तारञ्जहि काकुत्स्थ हयश्चैवोपनीयताम् अयश्चैवोपनीयताम् यज्ञश्छिद्रं भवत्येतत् यज्ञच्छिद्रं भवत्येतत् हाँ करेक्ट अगेन सॉरी यज्ञच्छिद्रं भवत्येतत् सर्वेषामशिवाय नः सर्वेषामशिवाय नः तत्तथा क्रियतां राजन् तत्तथा क्रियतां राजन् यज्ञोच्छिद्रः कृतो भवेत् यज्ञोच्छिद्रः कृतो भवेत् सोपाध्यायवचः श्रुत्वा सोपाध्यायवचः श्रुत्वा तस्मिन् सदसि पार्थिवः तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः वाक्यमेतदुवाचः गतिं पुत्रा न पश्यामि गतिं पुत्राण पश्यामि रक्षसां पुरुषर्षभाः रक्षसां पुरुषर्षभाः मन्त्रपूतैर्महाभागैः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः आस्थितो हि महाक्रतुः तद्गच्छत विचिन्वध्वम् तद्गच्छत विचिन्वध्वम् पुत्रका भद्रमस्तु वः पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वाम् समुद्रमालिनीं सर्वां
पृथिवीमनुगच्छथ पृथिवीमनुगच्छथ एकैकयोजनं पुत्राः एकैकयोजनं पुत्राः विस्तारमभिगच्छथ विस्तारमभिगच्छत राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत् प्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः उपध्याय गणाः सर्वे यजमानमथाब्रुवन् अयं पर्वणि वेगेन यज्ञियाश्वोपनीयते हर्तारञ्जहि काकुत्स्थ हयश्चैवोपनीयताम् यज्ञच्छिद्रं भवेत्येतत् सर्वेषामशिवाय नः तथा क्रियतां राजन् यज्ञो छिद्रः कृतो भवेत् सोपाध्यायवचः श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः गतिं पुत्रा न पश्यामि राक्षसां पुरुषर्षभाः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः तद्गच्छत विचिन्वन्द्वं पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वां पृथिवीमनुगच्छथ एकैकं योजनं पुत्राः विस्तारमभिगच्छत. Thank you, Mitchellji. So we will see the meaning now. Sri Rama, a scion of Raghu, felt supremely delighted to hear the speech of Vishwamitra. At the end of the discourse, he spoke as follows to the sage who shone as fire. Vishwamitra vacha shrutva kathante raghunandanaha uvacha paramapritaha munim deeptamivanalam. Then, may God bless you. I wish to hear this story at length. How did my forefather, King Sagara, perform the sacrifice, O Holy One? Shrotumichhami bhadrante vistarena kathamima purvajo me katham brahman yajnam vai samupaharat. Seized with wonder to hear that question of Sri Ram, Vishwamitra, for his part, replied to the scion of Kakutstha as follows, as though laughing heartily. Tasya tadvachanam shrutva kautuhalasamanvitaha Vishwamitrastu Kakutstham uvacha prahasanniva. Oh, hear, O Rama, a detailed account of sacrificial performance of the high-souled Sagara, the father-in-law of Lord Shankara, widely known by the name of Himavan, and the Vindhya mountain gazed on one another, Himavan overlooking Vindhya and vice versa. The aforesaid sacrifice took place in the region lying between the two ranges, O chief of men. Shruyatam vistaro Rama sagarasya mahatmanaha Shankarashvashuro. Shvashura is father-in-law. Shankarashvashuro namna Himavaniti vishrutaha Vindhya parvatamasadya Nirikshete parasparam Tayor madhye samabhavad Yajna sapurushottama. That land in the star, see the underlying meaning over there. The region intervening between the Vindhyan and Himalayan ranges has been designated as Aryavarta and declared in the Shastras as sacred. Aryavarta Punya Bhumi Madhyam Himavat Vindhayoho. Okay, so there's that reference. That land, O tiger among men, is really commended for sacrificial performance. Remaining at Sagara's beck and call, O dear Rama, a scion of Kakutstha, Anshuman, a great Kar warrior, who was armed with strong bow, played the role of attending the sacrificial horse during its wanderings as its guard. Assuming the semblance of an augur, Indra
stole away the sacrificial horse of Sagara while he was busy performing the said sacrifice on the day of Uktya, a liturgical ceremony. While the aforesaid horse of the high-souled Sagara was actually being taken away, all the priests officiating at the sacrifice forthwith addressed the sacrificer as follows. On the day of Uktya, the sacrificial horse is being taken away with vehemence over there. Kill the thief, O scion of Kakutstha, and let the horse be recovered. This obstruction in the sacrificial performance is calculated to bring ill luck to us all. Therefore, it may be so arranged, O king, that the sacrificial performance is cleared on this impediment. Hearing the report of the priests, including the family priests, gathered in that assembly, the king addressed the following words to his 60,000 sons. So the tradition goes. I do not perceive, my sons, giving the access of augurs to this sacrificial performance, O jewel among men. Since this great sacrifice is presided over by highly blessed souls consecrated by the recitation of holy texts, therefore, go and track out the thief, my beloved sons. May good luck attend you all. Ransack the entire globe, encircled by the oceans. Portion to yourself, my sons, land with an area of 1 square yojana, 64 square miles each, and score it. Each son gets so much, and the task has been given. Sahidesho naravyaghra prashasto yajna karmani tasyashvacharya kakutstha dridhadhanva maharatha अंशुमान करोत्तात सगरस्य मते स्थितः तस्य पर्वणि तञ्यज्ञं यजमानस्य वासवः राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत् ह्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः उपाध्याय गणाः सर्वे यजमानमथा ब्रुवन् अयं पर्वणि वेकेन यज्ञियाश्वोपनीयते हर्तारञ्जहि काकुत्स्थ हयश्चैवोपनीयता यज्ञछिद्रं भवत्येतत् सर्वेषामशिवाय नः तत्तथा क्रियतां राजन् यज्ञोच्छिद्रः कृतो भवेत् सोपाध्याय वचः श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः गतिं पुत्रा न पश्यामि रक्षसां पुरुषर्षभाः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः तद्गच्छथ विचिन्वध्वं पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वा पृथिवीमनुगच्छथ एकैकं योजनं पुत्राः विस्तारमभिगच्छथ. Radha Krishnan ji, next 6 verses till 20 we will do. Gacchata, I said correct. So, Yavaturaga Sandarshah यावत्तुरगसन्दर्शः Tavat Khanata Medini तावत् खनतमेदिनीम् तमेव हयहर्तारम् तमेव हयहर्तारम् मार्गमाणा ममाज्ञया मार्गमाणाममाज्ञया दीक्षितः पौत्रसहितः दीक्षितः पौत्रसहितः सोपाध्यायगणस्त्वहम् सोपाध्यायगणस्त्वहम् ह्यस्थास्यामि भद्रं वः इह स्थास्यामि भद्रं वः यावत्तुरगदर्शनम् यावत्तुरगदर्शनम् ते सर्वे हृष्टमनसः ते सर्वे हृष्टमनसः राजपुत्रा महाबलाः राजपुत्रा महाबलाः जगुर्महीतलौ राम जग्मुर्महीतलौ राम I didn't say ma, I think so. Jagmurmahitalau Rama. जग्मुर्महीतलौ राम
पितुर्वचनयन्त्रिताः पितुर्वचनयन्त्रिताः गत्वा तु पृथिवीं सर्वाम् गत्वा तु पृथिवीं सर्वाम् अदृष्ट्वा तं महाबलाः अदृष्टा तं महाबलाः अदृष्ट्वा अदृष्ट्वा तं महाबलाः योजनायामविस्तारम् योजनायामविस्तारम् एकैको धरणीतलम् एकैको धरणीतलम् बिभिदुः पुरुषव्याघ्राः बिभिदुः पुरुषव्याघ्राः बिबिदुः पुरुषव्याघ्राः वज्रस्पर्शसमैर्भुजः वज्रस्पर्शसमैर्भुजैः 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 भुजैः वज्रस्पर्शसमैर्भुजैः शूलैरशनिकल्पैश्च शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः फलैश्चाभिसुदारुणैः विद्यमाना वसुमती विद्यमाना वसुमती ननादरघुनन्दन ननादरघुनन्दन नागानां वध्यमानानाम् नागानां वध्यमानानाम् असुराणां च राघव असुराणां च राघव राक्षसानां दुराधर्षः राक्षसानां दुराधर्षः सत्त्वानां निनदोऽभवत् सत्त्वानां निनदोऽभवत् यावत्तुरगसन्दर्शः तावत् खनदमेदिनीं तमेव हयहर्तारं मार्गमाणाय ममाज्ञया दीक्षितः पौत्रसहितः सोपाध्यायगणास्त्वहम् इह स्यास्यामि भद्रं वः यावत्तुरगदर्शनं ते सर्वे हृष्टमनसः राजपुत्रा महाबलाः जग्मुर्महीतलं राम पितुर्वचनयन्त्रिताः गत्वा तु पृथिवीं सर्वाम् अदृष्ट्वा तं महाबलाः योजनायामविस्तारम् एकैको धरणीतलम् बिबिन्दुः पुरुषव्याघ्राः वज्रस्पर्शसमैर्भुजैः शूलैरशनिकल्पैश्च हलैश्चाभिसुदारुणैः विद्यामाना वसुमती ननादरघुनन्दन नागानां वध्यमानानाम् असुराणां च राघव राक्षसानां दुराधर्षः सत्त्वानां निनदोऽभवत्. Thank you, Radhakrishnan. Okay. So now what happens? If, however, you fail to trace him on the earth's surface, excavate the earth under my order, looking about for the very individual who has stolen away the horse till the horse is found. I, for my part, who stand consecrated, will stay here along with my grandson, Anshuman, and the priests officiating at the sacrifice till the horse is in sight. May good betide you. Bound by the words of their father, all those very mighty princes traverse the earth's surface with delighted mind, O Rama. Traversing the whole earth and yet not finding the horse, the mighty princes who were tigers among men
started excavating the earth with their arms, whose impact was as hard as that of a thunderbolt. Each digging land covering an area of 1 square yojana or 64 square miles. The earth groaned even as it was being dug with pikes hard as adamant as well as with most formidable plowshares, O Sayan of Prabhu. यावत् तुरगसन्दर्शः तावत् खनत मेदिनीं तमेव हयहर्तारं मार्गमाणाममाज्ञया दीक्षितः पौत्रसहितः सोपाध्यायगणस्वहम् इह स्थास्यामि भद्रं वः यावत् तुरगदर्शनं ते सर्वे हृष्टमनसः राजपुत्रा महाबलाः जग्मुर्महीतलं राम पितुर्वचनयन्त्रितः गत्वा तु पृथिवीं सर्वाम् अदृष्ट्वा तं महाबलाः योजनायामविस्तारम् एकैको धरणीतलम् दिदिदुः पुरुषव्याघ्राः वज्रस्पर्शसमैर्भुजैः शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः भिद्यमाना वसुमती तनादरघुनन्दन नागानां वध्यमानानाम् असुराणां च राघव राक्षसानां दुराधर्षः सत्त्वानां निनदोऽभवत्. I didn't read this meaning. There was a loud roar that could not be easily repressed of nagas, demons, ogres, and other living beings inhabiting the subterranean regions that were being killed in the course of the excavation. I got it. Last 6, though the time is up, we will complete this and then stop. Yojananam sahasrani योजनानां सहस्राणि shashtintu raghunandana षष्टिन्तु रघुनन्दन bibidhurdharanim rama बिभिदुर्धरणीं राम रसातलमनुत्तमम् रसातलमनुत्तमम् एवं पर्वतसंबाधम् एवं पर्वतसंबाधम् जम्बूद्वीपनृपात्मजाः जम्बूद्वीपनृपात्मजाः अनन्तो नृपशार्दूल खनन्तो नृपशार्दूल सर्वतः परिचक्रमुः सर्वतः परिचक्रमुः ततो देवास गन्धर्वाः ततो देवाः स गन्धर्वाः सासुराः सह पन्नगाः सासुराः सह पन्नगाः सम्भ्रान्तमनसः सर्वे सम्भ्रान्तमनसः सर्वे पितामहमुपागमन् पितामहमुपागमन् ये प्रसाद्य महात्मानम् ते प्रसाद्य महात्मानम् विषण्णवदनास्तदा विषण्णवदनास्तदा ऊचुः परमसन्त्रस्ताः ऊचुः परमसंत्रस्ताः पितामहमिदं वचः पितामहमिदं वचः भगवन् पृथिवी सर्वाः भगवन् पृथिवी सर्वाः खन्यते सगरात्मजैः. खन्यते There is no visarga. Bhagavan Prithvi Sarva भगवन् पृथिवी सर्वा Kanyate Sagaratmajaihi खन्यते सगरात्मजैः Bhavascha Mahatmanaha भगवश्च महात्मानः Vadhyante. No, I'm still thinking Visarga is there or not for that Sarva. Now I'm feeling it is there. Vadhyante Jalacharinaha वध्यन्ते जलचारिणः Ayam Yajnahanosmakam अयं यज्ञः नोऽस्माकम्
अनेनाश्वोपनीयते अनेनाश्वोपनीयते इति ते सर्वभूतानि इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः हिंसन्ति सगरात्मजाः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये बालकाण्डे 39 सर्गः बालकाण्डे 39 सर्गः। योजनानां सहस्राणि षष्ठिन्तु रघुनन्दन बिभिदुर्धरणीयु राम रसातलमनुत्तमम् एवं पर्वतसम्पादं जम्बूद्वीपं नृपात्मजाः खनन्तो नृपशार्दूल सर्वतः परिचक्रमुः ततो देवास गन्धर्वाः सासुराः सगपन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन् ते प्रसाद्य महात्मानं विषण्णवदनास्तदा ऊचुः परमसंत्रस्ताः पितामहमिदं वचः भगवन् पृथिवी सर्वाः। Is that okay? Visarga. भगवन् पृथिवी सर्वाः खन्यते सगरात्मजैः बहवश्च महात्मानः वध्यन्ते जलचारिणः अयं यज्ञः नोऽस्माकम् अनेनाश्वोपनीयते इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः। ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 39 बालकाण्डे का बालकाण्डे 39 सर्गः। हरि ओम तत्सत्। Thank you. Thank you, Lataji. Very nice. They excavated, O Scion of Raghu, land covering an area of 60,000 square yojanas as if to reach Rasatala, the sixth or the penultimate subterranean sphere, a region excelled by no other sphere in point of beauty, splendor, and amenities of life, O Rama. In this way, O tiger among princes, the 60,000 sons of Sagara went about excavating in all directions the land of Jambudvipa, thick with mountains. Agitated in mind, gods including Gandharvas, demons, and Nagas all sought the presence of Brahma, the progenitor of the entire creation. Glorifying the high soul Brahma on that occasion, they made the following submission to him with a doleful face. Greatly alarmed as they were, O Lord, the entire globe is being excavated, and many exalted souls and aquatic animals killed in the process by the sons of Sagara. The aforesaid sons of Sagara destroying all created beings, suspecting that whosoever comes before them was interfered with their sacrificial performance, and that the sacrificial horse has been taken away by him. Thus ends the canto 39 of Balakanda of the glorious Ramayana of Valmiki, the work of Rishi and the oldest epic. And what happens later, we'll see next Sunday. Yojananam sahasrani shashtintu raghunandana vididhurdharaniyam rama prasatalam evam parvata sambadham jambudvipan nrupatmajaha खनन्तो नृपशार्दूल सर्वतः परिचक्रमुः ततो देवास गन्धर्वाः सासुराः सहपन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन्
ते प्रसाद्य महात्मानं विषण्णावदनास्तदा ऊचुः परमसन्त्रस्ताः पितामहमिदं वचः भगवन् पृथिवी सर्वाः खम्यते सगरात्मजैः बहवश्च महात्मानः वध्यन्ते जलचारिणः अयं यज्ञः नोऽस्माकम् अनेनाश्वोपनीयते इति मे सर्वभूतानि हिंसन्ति सगरात्मजाः ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिहे आदिकाव्ये बालकाण्डे 39 सर्गः। हरि ओम् तत्सत्। श्री सीतारामचन्द्रार्पणमस्तु। With Krupa, we've completed 2 sargas. Hopefully next week those sargas are a little bigger. We should be able to complete them as well and see what happens later with the story. And it's in the Rama's lineage. The story is happening, the history which we need to know. That's in today's session. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om. Shri Gurubhyo Namaha. Harihi Om. Shri Sita Ramachandrarpanamastu. Hari Om everyone. Hari Om, Thank you so Varshaji. much for joining. Thank Hare you. Krishna. Thank you. Thank you so Thank much. you, Varshaji. Thank you, Sri. Hari Om.